त्वत्सेवोत्कः सौभरिर्नाम पूर्वं कालिन्त्यन्त द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले ताक्ष्यं साक्षाद् ऐक्षदाग्रे कदाचित् त्वद्वाहं तं सक्षुधं त्रिक्षसूनुं मीनं कञ्चित् जक्षतं लक्षयन् सः तप्तश्चित्ते शब्दवान् अत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता। तस्मिन् काले कालियः श्वेलदर्पात् सर्पारातेः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तः तद्दुरापं पयोगात्। घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षाः विक्षताः श्वेलवेगात् पक्ष्यव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातं। काले तस्मिन् एकदा क्षीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धामग्रीष्मभीष्मोष्मतप्ताः गोपालाः व्यापिबन् श्वेलतोऽयं नश्यज्जीवान् व्युच्युताङ्क्ष्मातले तान् विश्वान् पश्यन् अच्युत त्वं दयार्द्रः प्राप्यो बान्धं जीवयामासि दत्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः। किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेषु इत्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाक्षणेन पीतानन्दाः त्वां च दृष्ट्वा पुरस्तात् त्राग् आववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं श्वेलवेगो मुकुन्देति उक्तो गोपैः नन्दितो वन्दितो भूः। एवं भक्तान् मुक्तजीवानपि त्वं मुक्ताभाङ्गैः अस्तरोगांस्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पायाः वायुगेहाधिनाथ। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।